ॐ श्रीगणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्यमाक्षभिर्यजत्राः, स्थिरैरङ्गे तुष्टुवां सस्तनूभिः वेशं देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यं। रतं वच्मि, सत्यं वच्मि। अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमौ शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्धातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वजायते, सर्वं जगदिदं तत्त्वशिष्टति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरं। गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेन्दृद्धम् एतत्त्वं मनुस्वरूपं। गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुतररूपं नादसन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गण गणपते नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानोकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगिनावरः। नमो व्रातपतये, नमो गणपतये, नमः प्रथमपतये, नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षो योदिते स ब्रह्मा भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्बाध्यते, स पञ्चमहापापा प्रमुच्यते। सायं ध्यानो दिवसकृतं पापं नाशयति, प्रातर्ध्यानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपपो भवति, सर्वत्राध्यानोपविघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं, यो यदि महादास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामं दिते तं तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति, चतुर्धा मनश्रण जपति स विद्यावान् भवति। इति अथर्ववाक्यं ब्रह्माद्यावर्णं विद्यात् न बिभेति कदाचनेति। यो दुर्वाङ्कुर्जति स वैश्वणोपमो भवति, यो लाज्यर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् समिग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासनिधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्ना प्रमुच्यते, महादोषा प्रमुच्यते, महापापा प्रमुच्यते। स सर्वं विद्भवति, स सर्वं विद्भवति। यः एवं वेद इत्युपनिषत्। ॐ सहनाववतु सहनो भुनक्तु सवीर्यकरवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः।